अनुसारं दे मंत्रस्य गानं शिवांगी मिस्त्री भगिनी करिष्यति। शिवांगी भगिनी। धन्यवादः महोदय। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। धन्यवादः महोदय। धन्यवाद भगिनी। किरण पडसाल अवनीतलं पुनरवतीर्णास्यात् गीतगानं करिष्यति। किरण पडसाला। हरि ओम। अस्ति वा किरण पडसाला? आम्। वदतु, गायतु। अवनितलं पुनः अवतीर्णास्यात् संस्कृत गंगाधारा धीर भगीरथी वंशोऽस्माकं वयं तु कृते निर्धारा वयं तु कृते निर्धारा निपततु पंडित हर्षिरसि प्रवहतु नित्यमिदं वचसि प्रविशतु वैयाकरणमुखं पुनरपि वहतात् जनमनसि पुत्रसहस्रं समुद्धृतं स्यात् पुत्रसहस्रं समुद्धृतौ स्यात् यान्तु च जन्म विकारा धीर भगीरथी वंशोऽस्माकं धीर भगीरथी वंशोऽस्माकं वयं तु कृते निर्धारा वयं तु कृते निर्धारा ग्रामं ग्रामं गच्छाम संस्कृतशिक्षां यच्छाम सर्वेषामपि तृप्तिहितार्थं स्वक्लेशं नहि गणयेम कृते प्रयत्ने किं न लभेत कृते प्रयत्ने किं न लभेत एवं सन्ति विचारा धीर भगीरथी वंशोऽस्माकं धीर भगीरथी वंशोऽस्माकं वयं तु कृते निर्धारा वयं तु कृते निर्धारा या माता संस्कृतिमूला यस्या प्राप्ति सुविशाला वाङ्मयरूपा सा भवतु लसतु चिरं सा वाङ्माला सुरवाणीं धनवाणीं कर्तुम् सुरवाणीं धनवाणीं कर्तुं यतामहे कृतिशूरा धीर भगीरथी वंशोऽस्माकं धीर भगीरथी वंशोऽस्माकं वयं तु कृते निर्धारा वयं तु कृते निर्धारा अवनितलं पुनः अवतीर्णास्यात् संस्कृत गंगाधारा धीर भगीरथी वंशोऽस्माकं वयं तु कृते निर्धारा वयं तु कृते निर्धारा। अस्तु। उत्तमं महोदय। अस्माकं कार्यक्रमे उपस्थिताः अध्यक्ष महोदयाः अतिथि महोदयाः तेषां परिचयं स्वागतं च माला भगिनी निवेदयामि। माला भगिनी अध्यक्ष महोदयस्य भवती परिचयं कारयतु, स्वागतं करोतु।
माला भगिनी। सर्वेभ्यः नमो नमः। नमो नमः। सर्वेभ्यः नमो नमः। जयशंकर रावल महोदय अस्माकं कार्यक्रमस्य प्रमुख, सः सौराष्ट्र प्रान्तस्य पूर्ण कार्यकर अस्ति। अद्य गुजरात राज्य संस्कृत गांधीनगरे जो संस्कृत बोर्ड अस्ति तस्य अपि सः अध्यक्षः। सः सूर्य इव समग्र गुजरात राज्ये गुजरात राज्य समग्र गुजरात राज्ये सः सूर्य इव भाति। सः सदैव आचार्य रूपेण कार्य करोति। तस्य परिचय ददातु अहं मम सौभाग्यं मन्ये। जयसंगम भ्राता भवान् हार्दा स्वागतम्। अस्तु, धन्यवाद। धन्यवादः भगिनी। अस्माकम् अतिथिमहोदयस्य स्वागतं परिचयं च डॉक्टर सुरेशवैया महोदयः कारयिष्यति। सुरेश भाई। नमो नमः। सर्वेषां कृते नमो नमः। अद्य 15तः 25 पर्यन्तम् ऑनलाइन संस्कृत संभाषण वर्गस्य समापन समारोहे अतिथि विशेष उपस्थितः श्री सुरेश भाई मास्टर महोदयस्य अहम परिचय दास्यामि। इदानीम् अस्मिन् वर्ष भारतवर्षे सूर्यव्रत शोभते। तस्य कारण अस्ति राम जन्मभूमिस्य निर्माण कार्य अभवत्। किन्तु राम जन्मभूमि निर्माणस्य किञ्चितः पायारूप कार्यकर अस्ति। तस्मिन् एकः श्री सुरेश मास्टर महोदय अस्ति। सः सूरत विश्व हिंदू परिषद सदस्य कार्यकारी अध्यक्ष रूपेण भी कार्य करोति। एक उद्योगपति अस्ति। अस्माकं गृहे किचन एसेसरीज अस्ति। तस्य उत्पादन कार्ये भारतस्य विभिन्न राज्येषु तस्य उद्योग अस्ति। इदानीं संघचालक सूरत महानगर रूपेण सः कार्य करोति। अस्मिन् कार्यक्रमे भवतां हार्दं हार्दं स्वागतम्। नमस्कार। भरतभाई व्यास તમારો ઓડિયો મૂટ છે। धन्यवादः। अस्माकं कार्यक्रमे अध्यक्षरूपेण विराजमानाः सन्ति जयशंकर भाई रावल महोदयः। अतिथिरूपेण विराजमानाः सन्ति जयशंकर रावल महोदयः, सुरेश मास्टर महोदयः। तेषाम् अहं पुनः हार्दं स्वागतं करोमि। मम दिनचर्या इति प्रियंका कुशवाहा वदिष्यति। प्रियंका भगिनी, मम दिनचर्या। हरि ओम। अस्ति प्रियंका? अग्रे अस्माभिः सदैव ऑगस्ट मासतः वयं संभाषण शिबिरम् आयोजितवन्तः। अनन्तरं विविधाः स्पर्धाः अपि वयम् आयोजितवन्तः। तत्र सर्वत्र प्रति सप्ताहे प्रति शनिवासरे सदैव अस्माभिः सह अस्माकं हृदयवत् अस्माकं भ्रातृवत् यः सदैव अस्माभिः सह दूरवाणी मध्ये भी वार्तालापं करोति, सदैव संस्कृतेन वदति, सदैव संस्कृतेन लिखति।
सः महोदय किशोरभाई पटेल महोदयः सिङ्गापुरतः अस्माभिः सह अस्ति। इदानीं रात्रिसमयः अस्ति, तथापि अस्माकम् आमन्त्रणं स्वीकृत्य न दद्मः, तथापि महोदय तु उपस्थितिः भवति एव, किन्तु वयं विशेष आग्रहं कृतवन्तः महोदय भवतः उपस्थितिः आवश्यकी एव अस्ति। भवतु प्रातःकाले कार्यमस्ति, किन्तु अस्माभिः सह आगच्छतु। अतः किशोरभाई अस्माभिः सह अस्ति। अहं किशोरभाई महोदयाय विशेष निवेदयामि यत् भवान् अस्मभ्यं भवत् अनुभवविषये किमपि वदतु, कथयतु। किशोरभाई। धन्यवाद। नमो भरत महोदय। सर्वेषां नमो नमः। मम नाम किशोर, अहं सिङ्गापुरे निवसामि। अद्य समापन समारोह न अस्ति, अद्य आरब्धः अस्ति। किति जनाः पञ्जीकृत कृतवान्। अहं संस्कृत अपि किञ्चित् किञ्चित् गुजराती अपि प्रयोजन करोमि। કેટલા લોકોએ રજીસ્ટ્રેશન કરાવ્યું હતું, કેટલા લોકો જોઈન થયા અને આજે તમે કેટલા લોકો છો, તો આજે સાચી શરૂઆત છે. અહમ अपि 15 ऑगस्टे श्व षड्विंशति जान्युआरी अस्ति, प्रजा रिपब्लिक डे अस्ति। अहं स्वातंत्र्य दिवसे, भारतीय स्वातंत्र्य दिवसे संस्कृत पठनम् आरभ्य कृतवान्। भरत महोदय मम प्रथम शिक्षक अस्ति, सुरेश महोदय, मालिनी माला भगिनी, सर्वे उत्तम पद्धतेन संस्कृतं पाठयति। संस्कृत मह्यं रोचते, किन्तु संस्कृतं दश दिवसीय संभाषण वर्ग कृत्वा संस्कृतं सरल न भवति। अहं नित्यदिन प्रयत्नं करोति। एक वाक्य वदतु, एक शब्द वदतु, रोजे रोजे एक शब्द से बोलवानो, एक सेंटेंस बोलवानो। मैं कर्યું। પછી ઘરે મારા પત્નીએ બી ક્લાસ કર્યો, તો અમે રોજે રોજે થોડું બોલીએ। તો રોજે આ યાત્રા છે, આપણે સંસ્કૃતથી સંસ્કૃતિ સુધી પહોંચવાની આ યાત્રા છે। તો આ તો આપણી બધાની શરૂઆત છે। 6 મહિના થઈ ગયા તો બી હજી એમ લાગે છે કે હજી આજે જ ચાલુ કર્યું છે। રોજે રોજે નવું નવું કંઈક ને કંઈક મળે છે। તો एकम संभाषण वर्ग कृतवान् सूरत प्रान्ते, तदनन्तरं दिल्ली प्रान्ते संभाषण वर्गं कृतवान्। अनन्तरं द्वितीय मध्यम स्तरे 1 तः 5 अहम् अभ्यास कृतवान्। अधुना अहं पाणिनी शालायां अभ्यास करोमि। अतः सर्वे कृपया निरतं प्रयत्नं करोतु। सर्वे संस्कृत विशारद भवतु। संस्कृत सरलम भाषा अस्ति। एंड सुरेश भाई अમને કીધું હતું કે આપણે નાનું છોકરું આપણા ઘરમાં આવે તો આપણે એને કઈ ગ્રામર કે એબીસીડી કે ક ખ ગ નથી શીખવાડતા। આપણે શું પહેલા શીખે છે? બોલતા શીખે છે। એટલે આપણે ધીમે ધીમે પ્રયત્ન કરીએ તો અને આગળ જતા બધું આવશે। પણ પ્રયત્ન કરીને એક એક સરળ વાક્યો રોજે બોલીએ તો સારું પડે। અત્યારે તો આ સંસ્કૃત ભારતી આટલું મોટું કામ કરેલું છે કે આપણા ઘર સુધી નહીં, આપણે જે રૂમમાં બેસવું હોય ત્યાં બી આપણને પહોંચાડે છે સંસ્કૃત। તો આપણે તો ખાલી શીખવાનું જ છે। સંસ્કૃતની જે ગંગા પ્રવાહ આપણા ઘરમાં આવીને વહે છે, તો આપણે તો એમાં ખાલી નાહવાનું જ છે। તો આપણે બધા એમાં પ્રયત્ન કરશું। અત્યારે હું વધારે સમય નથી લેતો, એટલું જ કહું છું કે અહીંયા દૂર રહીને પણ મળે છે, તો તમને તો ત્યાં નજીક છે, ત્યાં પ્રત્યક્ષ શિબિરો બી થશે। તો બધા એમાં ભાગ લેજો અને આજુબાજુ આને આ સંસ્કૃતિ સુધી પહોંચવામાં ભાગીદાર બનીએ, એવી બધાને પ્રાર્થના। નમો નમઃ। ભરત ભ્રાતા। उत्तमं किशोर भ्राता। ग्रीष्मावकाशे अपि अस्माकं वर्गः भविष्यति, अतः अहम् इदानीमेव निवेदयामि किशोरभाई अस्माभिः सह एव भवेत्, अर्थात् ऑफलाइन वर्गः भविष्यति, आवासीय वर्गः। तो अहम् आमन्त्रणं ददामि। किशोरभाई न केवलं विद्याप्राप्ते, किन्तु विद्याप्राप्त्या सह महोदयः तन्मन धनेन सेवाकार्यं करोति। संस्कृत भारती मध्ये यः एव 63,000 रूप्यकाणि महोदय उक्तवान्। मम नाम न ददातु, किन्तु अन्येषां प्रेरणा भवेत् तदर्थं वदामि। 30,000 पूर्वं 10,000 रूप्यकाणि दत्तवान्। अनन्तरं या कापि परीक्षा भवति संस्कृत भारत्या पत्राचार माध्यमेन गौरवपरीक्षा, तत्र सर्वत्र महोदयः शीघ्रमेव आवेदनं करोति। अर्थात् कीदृशी रुचिः अस्ति, निष्ठा अस्ति इति दृश्यते।
अस्तु महोदय, धन्यवादः. એક બીજું ભરતભાઈ એક મિનિટ. હા, બીજું એક કહેવાનું કે ખાલી સંસ્કૃત ભણવાનું નથી, ભણાવવાનું બી છે. હું શિલ્પાબેન છે અહીંયા આ વર્ગમાં, શિલ્પાબેન પટેલ. અમે લોકો સાથે ભણ્યા અને અમે લોકો એક ક્લાસ બી ચલાવ્યો 20 દિવસનો બાળ કેન્દ્ર. એનાથી વધારે અમને શીખવા મળ્યું. એટલે આ બી 3-4 મહિનાની અંદર બધું શક્ય છે. એટલું જ કહેવા માંગુ છું. हाँ, संस्कृत भारती प्रांत दिल्ली द्वारा तत्र बाल केन्द्रस्य समापन कार्यक्रमः आसीत्. अर्थात् किशोरभाई तत्र शिल्पा पटेल भगिनी सूरततः सह शिक्षिकारूपेण सह शिक्षकरूपेण कार्यं कृतवन्तः एते सर्वे. अन्यः एकः महोदयः अस्ति, सः अपि जयेशभाई डालिया सूरतस्य अस्ति. सः अपि सहशिक्षकरूपेण बालकेन्द्रे कार्यम् एते सर्वे कृतवन्तः. अतः धन्यवादः. अस्माकं सूरते अपि आगामी सप्ताहे बालकेन्द्रस्य प्रारम्भः भवति. अतः आनन्दस्य विषयः अस्ति. बालकेन्द्रस्य प्रारम्भः भवति. बहूनां जनानाम् अस्माकम् उपरि दूरवाणी आगच्छति कि बालकेन्द्रं यदि चलति तर्हि वयम् अस्माकं बालकाः सन्ति तेभ्यः वयं प्रेषयामः. तो धन्यवादः किशोरभाई, भवान् सहशिक्षकरूपेण कार्यं कृतवान्. शिल्पा भगिनी, जयेशभाई सर्वे अतः सूरत अपि वयं सर्वे तस्य केन्द्रस्य प्रारम्भं कुर्मः. धन्यवादः. अग्रे प्रियंका कुशवाहा अस्ति वा? प्रियंका कुशवाहा, तो वदतु दिनचर्या. आम्, मम नाम प्रियंका अस्ति. अहम् अद्य मम दिनचर्या विषये वदामि. अहं प्रतिदिनं 6:00 उत्तिष्ठामि. 6:00तः 6:30पर्यन्तं दन्तधावनं स्नानं च करोमि. वीडियो उद्घाटनं करोतु. प्रियंका भगिनी, वीडियो उद्घाटनं अपि करोतु. आम्, उत्तमम्. अहं प्रतिदिनं 6:00 उत्तिष्ठामि. 6:00तः 6:30पर्यन्तम् अहं दन्तधावनं स्नानं च करोमि. 6:30तः 7:00पर्यन्तं योगासनं करोमि. तदनन्तरम् अल्पाहारं करोमि. मम माता गृहकार्यं करोमि. अहं सा सहायतां करोमि. 6:30तः 9:30पर्यन्तं अध्ययनं करोमि. 10:00 भोजनं करोमि. सपाद 10:00 विद्यालयं गच्छामि. तत्र अहं विविधान् विषयान् पठामि. सायं 5:30 अहं गृह आगच्छामि. 7:00तः 8:30पर्यन्तम् अहं संस्कृत पठामि. 8:30 भोजनं करोमि. 9:00तः 9:30पर्यन्तं दूरदर्शनं पश्यामि. 9:30 अहं पुस्तकं पठामि. 10:00 अहं शयनं करोमि. अस्तु, धन्यवादः. जयतु भारतं, जयतु संस्कृतम्. बहु समीचीनं. सुन्दरं प्रियंका. अग्रे अस्माभिः सह धनञ्जय भंज महोदय अस्ति. विश्वस्य वृत्तान्तं समाचारपत्रं प्रतिदिनं प्रकाशितं भवति सूरततः, दैनिक समाचारपत्रं. तस्य सम्पादक महोदय अस्ति. ये चम्बानी विद्यालय महोदय शिक्षकरूपेण कार्यं करोति. डॉक्टर धनञ्जय भंज महोदय अस्मभ्यम् उद्बोधनं करोतु. नमो नमः सर्वेभ्यः. सभायै नमः. अधुना अतीव सन्तोषस्य विषयः एष क्षणः अपि सुवर्णकालः. सन्ध्यायां रात्रौ 9:15 अपि शताधिकाः छात्राः विद्यमानाः सन्ति. शैत्यकाले शैत्यप्रभावात् दूरे अपि सर्वे गृहिण्यः, भ्रातरः, भगिन्यः सिङ्गापुरतः किशोरभाई पटेलः, ओडिशा, पश्चिमबंग, गुजरात, महाराष्ट्र विविधेभ्यः प्रदेशेभ्यः आगताः सर्वेषाम् अतिथीनाम् अहं स्वागतं करोमि. अस्माकं सौभाग्यं यत् गुजरात प्रदेशे प्रथमवारं गुजरात संस्कृत परिषद इत्यस्य स्थापनम् अभवत्. संस्कृत भारत्याः महता प्रयासेन तत्र परिषदि अस्माकं सुयोग्यः सन्तानः
गुजरातस्य जयशंकर रावल महाभागः अध्यक्षरूपेण विद्यमानः तस्मै चरणारविन्दे प्रणाम करोमि। अस्माकं सूरत महानगरे सुरेश भाई मास्तरः यः राष्ट्रीय स्वयंसेवक संघस्य मुख्य रूपेण कार्यं करोति, तस्य चरणकमले प्रणमामि। प्रोफेसर भरत व्यासः मम दीर्घकालात् परिचितः, डॉक्टर सुरेश अभया अपि माला भगिनी अपि, एते त्रयः त्रिमूर्ति एव त्रिदेववत् समग्र सूरत नगरे, न तु सूरत नगरे अपितु दक्षिण गुजराते अनायासं प्रावीण्यं प्रदर्शयन्तः संस्कृतस्य संवर्धनाय, संरक्षणाय, सुरक्षायै सततं कार्यनिष्ठाः सन्ति। तेषां कृते साधुवादाः। किशोर भाई पटेल विशेष प्रणामः। अस्माकं अस्माकं पटले अधुना ये सर्वे विद्यार्थिनः सन्ति, अहं तु वदामि वयमपि विद्यार्थिनः, अहमपि विद्यार्थिनः। 20 वर्षेभ्यः सूरतनगरे पाठयामि, 10 वर्षेभ्यः संस्कृत समाचार वृत्तपत्रस्य अहं सम्पादकत्वरूपेण कार्यं करोमि, तथापि प्रतिदिनं किञ्चित् किञ्चित् नवीनतां प्राप्नोमि। अतः भवतां कृते भरत व्यास महोदयस्य, सुरेश अभया महोदयस्य, माला भगिन्या महोदयायाः महता प्रयासेन प्राथमिक स्तरे 10 दिवसीय संभाषण शिबिरस्य अद्य समापन शिबिरं न भवति। किशोर भाई महोदयेन सम्यक् उक्तम्, अद्य प्रारम्भिकं पर्व। अधुना एव वयं सर्वे संकल्पबद्धाः भविष्यामः यत् 10 दिवसस्य परिश्रम वृथा न गच्छेत्। प्रतिदिवसं होरा एकं वयं परिश्रम्य 10 होरा मध्ये यत् किञ्चित् प्राप्तवन्तः तस्य पुनरावर्तनं करणीयं, तस्य पुनः पुनः अभ्यासनं करणीयं। तेनैव भरत भ्रातुः, सुरेश भ्रातुः, माला भगिन्याः परिश्रमः सार्थकत्वं प्राप्स्यसि। अधुना बहवः वक्तारः सन्ति, नर्तक्यः सन्ति। अत्र अहम् अतीव प्रशंसां करिष्यामि प्रतिभा भगिनी। सा 10 दिवसेभ्यः शान्तचित्ता अत्र पठति। अधुना सर्वे किमपि किञ्चित् किञ्चित् वक्तुकामाः। अहम् अधिकं समयं न नेष्यामि। अस्माकं संस्कृतस्य वृत्तपत्रस्य विश्वस्य वृत्तान्तस्य कृते एकनिमेषं कथयित्वा विरमामि। दैनिकं संस्कृतं वृत्तपत्रं समग्र भारते एकमेव सूरतनगरे, सूर्यपुरनगरे प्रकाशितं भवति इति अस्माकं गौरवस्य विषयः। संस्कृत भारती इति सामाजिक शैक्षणिक संस्थायाः नित्यनैमित्तिकी कार्यप्रवाहस्य, कार्यकलापस्य फटचित्र माध्यमेन संक्षिप्त वृत्तानि वयं प्रकाशवान्। अतः अद्य संध्याकालस्य कार्यक्रमस्य वार्ता अपि श्वः अथवा परश्वः वयं प्रकाशनं करिष्यामः। अधुना अहं सर्वेभ्यः छात्रेभ्यः, सर्वेभ्यः भगिनीभ्यः निवेदयामि, किञ्चित् किञ्चित् वदतु, किञ्चित् किञ्चित् लिखतु। व्याकरणदृष्ट्या दोषारोपणं न पश्यतु। सर्वं कौशलेन भवति, सर्वं साहसेन भवति, सर्वं प्रयासेन भवति। जयतु संस्कृतं, जयतु भारतं, जयतु विश्वभारती, जयतु संस्कृत भारती। नमो नमः। उत्तमं महोदय। अभ्यासः आवश्यकः, यथा स्वाध्यायः भवति तथैव प्रतिदिन अभ्यासः। धन्यवादः। अग्रे अहं निवेदयामि, अस्माभिः सह नीलेश भाई पंड्या महोदय अस्ति, शिक्षक अस्ति उत्तमः। सः वार्ताकथनं करिष्यति। योजकस्तत्र दुर्लभः। नीलेश भाई। हरि ओम। नीलेश भाई पंड्या। सर्वेभ्यः नमो नमः। मम नाम नीलेशः। अहं सूरत महानगरे अमरोली ग्रामस्य मध्ये वसामि। इदानीम् अहम् एकं चित्रं कथयामि। सर्वे पश्यन्तु एवं शृण्वन्तु। एकः उष्ट्रः अस्ति। उष्ट्रः स्वभावेन वक्रः अस्ति। सः सर्वदा दोषमेव पश्यति। एकदा सः वने अटति। मार्गे सः वृक्षस्य उपरि
एकं सुखं पश्यति। उष्ट्रः सुखाय कथयति, हे सुख तौ चंचु वक्रास्ति, सुखः लज्जां भवति। उष्ट्रहस्ति उष्ट्रहस्ति अग्रे चलति। मार्गे सः कुक्कुरं पश्यति। उष्ट्रः कुक्कुराय कथयति, हे कुक्कुरं तौ पुच्छं वक्रम् अस्ति, कुक्कुरं लज्जाम् अनुभवति। उष्ट्रहस्ति अग्रे चलति। मार्गे बकः अस्ति। बकं दृष्ट्वा उष्ट्रः वदति, हे बकः त्वं ग्रीवाया वक्रास्ति। बकः उष्ट्रं प्रति पश्यामि अपि न, उष्ट्रः हस्ति अग्रे चलति। मार्गे शृगालः मिलति। शृगालः पृच्छति, उष्ट्रभ्रातः स्वास्थ्यं समीचीनं वा, कथमस्ति? उष्ट्रः वदति, स्वास्थ्यं समीचीनं, किन्तु अन्यत किमपि समीचीनं नास्ति। उष्ट्रः वदति, शुकस्य चंचुवक्रा, कुक्करस्य पुच्छं वक्रं, बकस्य ग्रीवावक्रा। शृगालः वदति, शुकस्य चंचुवक्रा, किन्तु सः मनुष्यवाणीं वक्तुं शक्नोमि। कुक्करस्य पुच्छं वक्रं, किन्तु सः स्वामी भक्त अस्ति। बकस्य ग्रीवायाः वक्रा, किन्तु तस्य एकाग्रता प्रचलिता। भवान् तस्य सर्वाणि अंगानि वक्राणि सन्ति, किन्तु भवान् मरुभूम्याः नृपः अस्ति। अपि च तेषां चंचो पुच्छस्य ग्रीवायाः च प्रयोजनमस्ति, निरर्थकं नास्ति। अमन्त्रम् अस्ति मूलम् अनौषधम्, अयोग्यः पुरुषः नास्ति, योजकः तत्र दुर्लभ। धन्यवाद। पठत। उत्तम भ्राता नीलेश भाई। पश्चिम बंगालतः अरविंद भाई, मम दिनचर्या वदतु। अरविंद भाई। अरविंद दिनचर्या। अग्रे तृषा हेतु भगिनी अभिनय नृत्यं कर्तुं सज्जा भवतु। तत्पूर्वम् अहं मोहन भाई मोर महोदय निवेदयामि। कबीरदंडी महाकवि कालिदास विषये वदतु मोहन भाई मोर महोदय। मोहन भाई मोर महोदय। अस्माभिः सह शिकागो USA तः अस्ति मुकुंद भाई पंचाल महोदयः। स्वामी दयानंद विषये वदिष्यति। मुकुंद भाई पंचाल महोदय। आम्। अहं मुकुंद पंचाल वदामि। अहं USA शिकागो शहरे वसामि। सर्वेभ्यो नमो नमः। सुप्रभातम्।
प्रथमम् अहं स्वतन गणतंत्र दिनस्य कृते सर्वेभ्यः शुभकामना पाठयामि। स्वामी दयानंद सरस्वती महोदयस्य जन्म गुजरात प्रदेशस्य शंकारा नगरे फरवरी मासस्य 12 दिनांके 24-18 वर्षे अभवत्। स्वामी महोदयस्य शैशवावस्थायां नाम मूलशंकर आसीत्। शैशवावस्थायां स्वामी महोदय परम शिव भक्तः आसीत्। स्वामी महोदयस्य गुरोः नाम विरजानंद सरस्वती आसीत्। स्वामी दयानंद सरस्वती महोदय 1487-18 वर्षे आर्य समाजस्य स्थापनाम् अकरोत्। स्वामी महोदय एकः उत्तमः समाजसेवकः सन्यासी आसीत्। स्वामी दयानंद वेदानाम् उपरि भाष्यम् अकरोत्। वेदानां महत्त्वमपि प्रतिपादितवान्। स्वामी महोदय सत्यार्थ प्रकाशः इति नाम्ना पुस्तकमपि लिखितवान्। स्वामी दयानंद महोदय अक्टोबर मासस्य 23 दिनांके 83-18 वर्षे पंचतत्व प्राप्तवान्। जयतु संस्कृतं, जयतु भारतम्। ओम ओम ओम। धन्यवाद। उत्तमं महोदय, अस्माभिः सह 10 दिनपर्यन्तं भवान् पठितवान्, उत्तमं वदति, पुनः अपि अस्माभिः सह भविष्यति। उत्तमम्। अग्रे मोहन भाई मोर महोदय महाकवि कालिदास दंडी विषये वदिष्यति। मोहन भाई मोर महोदय। नमो नमः सर्वेभ्यो गुरुभ्यो। अहम् अद्य कालिदासः तथा दंडी विषये एकं प्रसंगस्य वर्णनं करोमि। वयं सर्वे जानीमः उपमा कालिदासस्य इति। दण्डिनम् अपि वयं जानीमः, किन्तु द्वयोः मध्ये एकः विवादः आसीत्। कालिदासः वदति अहं सर्वश्रेष्ठः, दण्डी अपि वदति अहमपि सर्वश्रेष्ठः, जगत्ख्यातः। किन्तु कः श्रेष्ठतरः इति निश्चितं नास्ति। तेन कारणेन तद् विवादस्य निवारणाय अन्यत्र भ्रमणं कृत्वा ग्रामं ग्रामं वनं वनं गच्छतः। एकस्थले एकग्रामे एका युवा भार्या अस्ति। वृद्धपति पतेः सेवां करोति। कुतूहलं विस्मयं कालिदासः चिन्तयति, किमत्र दण्डी अपि विचारयति। तत्र गच्छतः जलं ददातु इति पृच्छतः। सा स्त्री जलमादाय आगच्छति, जलं ददाति, पृच्छति चेत् परिचयं ददातु भवान्। कालिदासः वदति, किं मां नहीं जानाति भवती? अहं विश्वविख्यातः कालिदासः अस्मि। दण्डिनः अपि स्वयं परिचयं ददाति, अहं विश्वविख्यातः प्रचलितः कविर्दण्डी। सा स्त्री आगमनस्य कारणं पृच्छति। कस्मात् कारणात् आगन्तवन्तौ? कालिदासः उत्तरं ददाति, अहं कविषु श्रेष्ठः, किन्तु दण्डी वदति अहं श्रेष्ठः। श्रेष्ठतरः कः इति विवादस्य निवारणाय ग्रामं ग्रामं वनं वनं भ्रमावः। शास्त्री वदति, ओ ममाङ्गणं पवित्रं जातं। कालिदासः महोदयः विश्वविख्यातः कविः, दण्डी अपि अत्र
मम आंगणं पवित्रं जातम् यथाविधं स्वागतम् अपि करोति सा। सा वदति अहं विदुषी नास्ति पंडितापि नास्ति किन्तु मम पिता विद्वान् आसीत् तेन एका पंक्ति लिखिता किन्तु द्वितीया नास्ति। मम पिता पंचतत्वं गतः सा पंक्ति अर्धासी एक पंक्ति एका पंक्ति लिखिता यदि अहम प्रतीक्षा करोमि अहम तत् पंक्ति पठामि भवन्तौ महन्तौ मम प्रतीक्षा पूर्णं भविष्यति। अहम पठामि अहम ददामि तत् पंक्ति। कालिदासः वदतु शीघ्रं वदतु वयं पादपूर्तिं करिष्यामः वयं पंडितौ। तेन सा स्त्री उक्ता पठतु वचो जीवितयो रासीत् बहि निस्सरणे रणः। वचो जीवितयो रासीत् बहि निस्सरणे रणः। प्राण और वाणी की लड़ाई में कौन पहला चला जाता है उसका अर्थ ऐसा होता है दंडिनः तद काव्यं धृत्वा शीघ्रं पुनर्ददाति मया रचितं पादपूर्तिं पूर्णं। सा स्त्री विचारयति अल्पेन कालेन संपूर्णं जातं पठतु भवान्। दंडी तद काव्यं पठति अदीन दीन भावस्य याचमानस्य देहिन अदीन दीन भावस्य याचमानस्य देहिन वचो जीवितयो रासीत् बहि निस्सरणे रणः। अदीन दीन भाव जिसने जिंदगी में कभी कहीं से कभी मांगा नहीं है उनके जीवन में परिस्थिति वशात एक बार भी मांगने का मौका आता है समय आता है तब अंदर से प्राण कहता है नहीं मांगना अगर मांगेगा तो मैं चला जाऊंगा मर जाऊंगा। वचो जीवितयो राशि बहि निस्सरणे रणः अति उत्तमं काव्यम्। अदीन दीन भावस्य याचमानस्य देहिन वचो जीवितयो राशि बहि निस्सरणे रणः प्राणः प्रथमं गच्छति। कालिदासः स्वयं काव्यं ददाति सः वदति मयापि रचितं किन्तु अविवेकः न कर्तव्यः तस्मात् तदनन्तरम् अहं मम काव्यं निवेदयामि। शास्त्री वदति भवतु वदामि। कालिदासः पठति यामीति प्रियपृष्ठाया कंठाया कंठवर्त्मनि यामीति प्रियपृष्ठाया कंठाया कंठवर्त्मनि वचो जीवितयो रासीत् बहि निस्सरणे रणः। एक નવીન જ પરણેલું યુગલ અને બીજે દિવસે એમને મિલિટરીમાં જવાનું હોય છે ત્યારે એમ કહે છે કે હું જાઉં છું દરવાજે ઊભો છું પોતાની પત્નીને કહે આઈ એમ ગોઈંગ બાય બાય પરંતુ તત સમયે એમની જે પત્ની હતી તે એ જવાબ આપી બોલવા જાય કે આવજો ત્યાંનું પ્રાણ પંખેરું ઉડી જાય। યામીતિ પ્રિય પૃષ્ઠાયા કંઠાયા કંઠવર્ત્મનિ વચો જીવિતયો રાશિ બહિ નિસ્સરણે रणः। काव्यद्वयं श्रुत्वा शास्त्री वदति परिणामं ददाति कविर्दण्डी न संशय। यदि प्रथम स्थाने कः अपि विराजयति कविर्दण्डी। एतत् श्रुत्वा क्रोधितः कालिदासः वदति मम कृते द्वितीयं स्थानं नास्ति। कालिदासस्य कृते प्रथमं स्थानं नित्यमेव मया न दृष्टं द्वितीयं स्थानं। मूर्खासि किं वदसि। एतत् समये सा स्त्री स्वयं रूपं प्रकटीकरोति। सा सामान्य महिला नास्ति सा सामान्य स्त्री नास्ति सा स्वयं सरस्वती अस्ति। सा वदति हे कालिदास प्रथम स्थाने दंडी एव विराजयति कविर्दंडी न शंशय। तत्समये कालिदासः वदति कोऽहं दुरितानि शब्दानि प्रयोगं कुर्वन्ति कोऽहं
तत्समये सरस्वती वदति कालिदासः दण्डी प्रथमस्थाने अस्ति किन्तु भवान् मम हृदये स्थितः त्वं मामकी तनुः मम हृदयमस्ति कविर्दण्डी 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 न संशयः इति ते संशयो मा भूत् तमेव मामकी तनुः इति श्रुत्वा कालिदासः प्रसन्न भूत्वा नमस्कारं करोति इति वार्ता। नमो नमः। उत्तमं मोहन भाई। सर्वेभ्यः नम्र निवेदनम् इतः परं ये वदन्ति गायन्ति किमपि किन्तु निमेषद्वयं केवलं 2 मिनट बोलने का, ज्यादा क्योंकि बहुत लोग बोलने वाले हैं, नहीं तो 2 घंटा से भी ज्यादा टाइम हो जाएगा। तो सब को भी सुबह में कल प्रोग्राम भी है, अतः वयं जानीमः तो अधिकं वयं न वदामः, किञ्चित् कुर्मः। श्लोकमपि वदामः चेत् श्लोकद्वयमेव, व्याख्यानं कथा अपि वयं कट् कुर्मः, अधिकाधिकं निमेषद्वयमेव वदामः। अस्तु, धन्यवादः। अस्माभिः सह अस्माकं गुजरात प्रान्तस्य संस्कृतभारत्याः अध्यक्षमहोदयाः श्री कृष्णप्रसाद निरोला महोदय अपि आगताः सन्ति। महोदयस्य कार्यक्रमः आसीत् 8:30 विद्वत् परिषद, अतः अहम् आमन्त्रणं दत्तवान्, किन्तु महोदय उक्तवान् मम नाम न स्थापयतु, अहं मध्ये यदि समय मिलिष्यति आगमिष्यामि। अतः महोदय आगतवान् अस्ति, महोदयस्य हार्दं स्वागतमस्ति। महोदयः निरोलाजी पूर्वं भागवत विद्यापीठ सोला मध्ये प्रधानाचार्यरूपेण कार्यं कृतवान्, अनन्तरं नडियादे ब्रह्मर्षि संस्कृत महाविद्यालये प्रधान आचार्यरूपेण कार्यं कृतवान्। इदानीं संस्कृतभारत्याः गुजरात प्रान्तस्य अध्यक्षरूपेण महोदय कार्यं करोति। तो महोदय सार्धं स्वागतम्। अहं महोदयाय निवेदयामि भवन्तः अस्मभ्यं सर्वेभ्यः शुभाशीर्वादं ददातु। पूज्य गुरुजी। ओहो, इदानीमेव बैठक समाप्तः, अनन्तरं द्रष्टुमेव उपस्थितः आसम्। तो सर्वेभ्यः अभिनन्दनं। ये संस्कृत संभाषणे समागताः ये पुण्यशालिनः जनाः, तेषां कृते अहम् अभिनन्दनं करोमि। सत्यं संस्कृतेनैव भारतीयः भवति। जनः तदा एव भारतीय वक्तुं शक्नोति यस्य जीवने भारतं भवति। भा नाम ज्ञानं, तस्मिन् रतम्। अतः इदानीं ये सर्वेपि भारतीयाः जाताः, अतः अस्माकम् एका संकल्पना अस्ति, सर्वेपि जनाः ग्रामे ग्रामे जने सर्वमपि सामान्यतया स्वपरिचयं दातुं सक्षमाः सर्वेपि भवेयुः इति प्रयत्नः करणीयः। भवन्तः पठन्ति, अन्येषामपि पाठयन्तु, प्रेरयन्तु। 10 अग्रिम 5 वर्षेषु एकः अपि ग्रामः अवशिष्टः न भवेत्, एकोपि जनः अवशिष्टः न भवेत् यः संस्कृतं वक्तुं न पारयेत्। सर्वेभ्यः पठनं करणीयम्। ये अत्र सम्भाषणं कृतवन्तः ते केवलं सम्भाषणं कृत्वा विरामः न करणीयः, आरम्भः करणीयः। एक प्रथमपङ्क्तिः अस्ति, अतः इतः आरम्भः अस्ति, पठनस्य आरम्भः अस्ति। एतत् तु केवलं भोजनस्य शोप् अस्ति, रुचिवर्धनाय एव अस्ति। अतः रुचिवर्धनार्थं शास्त्रपठनं करणीयम्। अस्माकं महाभारतस्य पठनं करणीयं, रामायणस्य पठनं करणीयं, काव्यस्य पठनं करणीयं। यत् अस्माकं शास्त्रेषु ज्ञानभण्डारः अस्ति, कथं जीवितव्यं, जीवनस्य कलाशास्त्रेषु वर्तते, तत् अवश्यमेव अस्माभिः पठनम् अस्ति। सम्भाषणतः शास्त्रपर्यन्तं गन्तव्यम् अस्ति। अतः अधिकं न उक्त्वा सर्वेभ्यः अभिनन्दनं कृत्वा विरमामि, ददामि। नमो नमः। अस्तु, नमो नमः गुरुजी, अहं द्रष्टुमेव धन्यवादः। समागतः। मया तु वयम् आनन्दम् अनुभूतवन्तः। संस्कृते यथा अस्ति वैष्णवजन तु गुजराती भाषायाम् अहम् एका पङ्क्ति वदामि। वैष्णवजनं तु
एनं ब्रूमः देवभाषां यो जानाति रे पठति नित्यं देवभाषां वदति नित्यं देवभाषाम् अभिमानं नो कुरुते रे। एतादृशाः अस्माकं गुरुचरणाः सन्ति। वयमपि एतादृशाः भवामः। कदापि अभिमानं न कुर्मः। भवतु किमपि कार्यं कुर्मः किन्तु अभिमानम् अस्माकं हृदये न गच्छेत्। धन्यवादः गुरुजी। अग्रे अहं निवेदयामि संस्कृतस्य महत्त्वं चिंतन भाई राज्यगुरु। हरि ओम्। चिंतन भाई राज्यगुरु संस्कृतं पठितवान् अस्ति। आरक्षकरूपेण सूरत् महानगरे कार्यं करोति। उत्तमरीत्या संस्कृतेन वदति। तो हार्दं स्वागतं चिंतन भाई। धन्यवादः। नमो नमः। सदाशिवसमारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। विषयं सर्वे एव जानन्ति। अस्माकं विषयं तदेव यद् पूर्वाचार्यैः अपि उक्तं यत् संस्कृतस्य प्रचारः प्रसारः जनैः जनैः ग्रामेषु ग्रामेषु वा एकस्य प्रत्येकस्य पुरतः भवेत्। परम् अस्माकं लक्ष्यं तादृशं स्यात् यदा कश्चन नूतनः लघुबालकः भवति सः स्वस्य जीवने भाषायाः शिक्षणं पूर्वं न अर्जयति, परं सः शनैः शनैः वक्तुं पारयति। तद्वदेव अस्माकमपि उत्तरदायित्वं तदेव यद् यदि वयं पाठशाला मध्ये न गताः, वयं संस्कृतस्य व्याकरणं न जानन्ति, तदस्माकं हानि वा अस्माकं ह्रासः अस्माकं दुर्भाग्यम् इति न पुरा कल्पनीयम्। एवं च साम्प्रतयुगे संस्कृतस्य किं महत्त्वं भवितुं शक्नोति, संस्कृतेन जनानां कीदृशम् उत्तमं कार्यं भवितुं शक्नोति, तदर्थम् अस्माभिः चिन्तनं करणीयम्। यथा पूर्वम् अस्माभिः पाठितं यद् कृत्वा प्रयोगः एवं तुमुन् प्रत्ययस्य प्रयोगः, येन भाषायाः सरलता अपि सुयोग्यतया भवति। एवं ये केऽपि अन्यं कार्यं कुर्वाणाः जनाः सन्ति तेषां जीवने शब्दानां प्रायः भारतीयाः सर्वाः भाषाः भवन्ति, तस्याः सर्वाणि शब्दानि प्रायः संस्कृतयुक्तानि एव भवन्ति। कापि भाषा भारतीया तादृशी न यत्र संस्कृतं न भवति। अतः अधुना अस्माकं भारते न केवलं परं विदेशेषु अपि अस्माकं वर्णव्यवस्था या वर्तते, ऐ ऊण् इत्यादिकं यद् वर्तते, कुतः अस्माभिः वर्णानां प्रयोगः करणीयः येन बालकानां स्पष्टता भवति। एवं च नवीन कार्यक्रमाः अपि भवन्ति। यथा कन्दुकक्रीडा भवन्ति क्रिकेट्, तर्हि तस्य कामेण्ट्री यद् अस्माभिः उच्यते सा अपि तादृशी वाणी भवति यस्मिन् संस्कृतेन प्रयोगो भवति। कुत्रचित् अस्माकं तादृशं वातावरणमपि भवति यत्र शब्दानां प्रयोगः, धातूनां प्रयोगः इत्यादिकं क्रीडाद्वारा अपि अस्माभिः तत् ज्ञातुं शक्नुमः। तादृशानि कार्याणि अस्माभिः संयोजितव्यानि। एवं च अन्ते एकं श्लोकं स्मरामि, उद्योगिनं पुरुषसिंहमुपैति लक्ष्मी देवं न देयमिति का पुरुषा वदन्ति। यदि वयम् एवं चिन्तयामः संस्कृतं जनाः कथं जानिष्यन्ति वा कथं कार्यं तस्य भविष्यति वा कथं तस्य उपयोगः भविष्यति, इयं केवलं संस्कृतं केवलं भाषारूपेण यदि वयं चिन्तयामः चेत् वयं योग्यः न। कारणं संस्कृतं संस्कृतिस्तथा इति एकं श्लोकम् अस्ति, तत्र लिखितं यत् भारतीयं यत्किमपि वर्तते तत् सर्वं संस्कृतं संस्कृते एव वर्तते। अतः अस्माभिः चिन्तनीयं कथं संस्कृतस्य उपयोगः करणीयः जीवने एवं कथं संस्कृतस्य प्रचारः प्रसारः च करणीयः इति अस्ति। धन्यवादः। उत्तमं, धन्यवादः। अग्रे अस्माभिः सह हर्षद भाई पटेल महोदय अस्ति। तस्य महोदय पुत्री अभिनयगीतं करोति संस्कृतेन। केवलं निमेषद्वयमेव महोदय, अनन्तरं पिधानं करोतु। केवल 2 मिनिट। तृषा हेतु, तृषा तथा हेतु पटेल अस्ति वा? हर्षद भाई पटेल महोदयस्य पुत्री तृषा तथा हेतु अभिनयगीतं नृत्यगीतं करोति।
हरि ओम। अग्रे केना श्लोकपाठं करोति? केवलम् एकं श्लोक, एक श्लोकेन अस्ति वा? मंसूरी, फिरदौस, नर्मदाष्टकं केवलम् एकमेव श्लोकम्। भरतभाई ओम। भ्राता सा द्वौ बालिका नृत्यं करोति किन्तु ऑडियो न भवति। हाँ ऑडियो न भवति। ओके, अग्रे वयं गच्छामः। हाँ, बकस्य प्रतिकारः अंकिता भगिनी अस्ति वार्ता नास्ति। संस्कृतस्य महत्त्वं रागिनी कागलकर, रागिनी भगिनी। हेलो सर। आम, हाँ वदतु। मंसूरी फिरदौस। हाँ वदतु। हाँ, नर्मदा अष्टकम्। भगिनी। आम, हाँ ओके ओके। हाँ। सबिंदु सिंधु शुष्कल तरंग भंग रंजितम् द्विप्सस्त पाप जात जात कारिवार संयुतम् कृतांत दूत काल भूत वीतिहारि वर्मदे त्वदीय पाद पंकजं नमामि देवी नर्मदे त्वदीय पाद पंकजं नमामि देवी नर्मदे। अस्तु। उत्तमं। मंसूरी फिरदौस अस्माभिः सह प्रतिदिनं भवती पठति संस्कृतेन, महाविद्यालये सा पठति। धन्यवादः। हास्यकनिका सुषमा पटेल अस्ति वा? एका एव, एकमेव, अधिकं न, एका हास्यकनिका। आं भ्राता। आम्। अहं सुषमा पटेल अस्मि। आपणिकः ग्राहकं प्रति एतत् यन्त्रं क्रीणातु क्रयणयोग्यम् अस्ति। ग्राहकः एतस्य का विशेषता अस्ति? आपणिकः एतत् यन्त्र भवतः 50% कार्यभारम् अल्पं करिष्यति। ग्राहकः तर्हि कृपया 2 यन्त्रे ददातु। शिक्षकः छात्रस्य गृहकार्यं दृष्ट्वा भवतः गृहकार्ये बहवः दोषाः तान् अपि भवान् एकः एव करोति। छात्रः महोदय एते सर्वा दोषाः अहम् एकः एव न करोमि। गृहपाठेन लेखेन मम पिता अपि सहायतां करोमि। अस्तु, उत्तमं। धन्यवाद। अग्रे रागिनी कागलकर, संस्कृतस्य महत्त्वं। रागिनी भगिनी अस्ति वा? प्रतिभा आचार्य भगिनी भारतीय नृत्य विषये वदिष्यति। प्रतिभा आचार्य भगिनी। नमस्कारः, मम नाम प्रतिभा आचार्य। अहं कलाकारः अस्मि। अहं संस्कृतभाषायां शास्त्रीयनृत्ये विषये वदामि। संस्कृतसाहित्ये संगीतशास्त्रं पुस्तकं मुनिभरतः नाट्यशास्त्रं रचितवान्। सामवेदे अपि नाट्यगुणस्य वर्णनं भवति। भारते नृत्यं द्विप्रकारं, शास्त्रीयं लौकिकं च। कथकं, भरतनाट्यं, कथकली, ओडिसी, कुचिपुड़ी, मणिपुरी, मोहिनीअट्टं च शास्त्रीय नृत्यानि। नृत्य साधना देव्याः पूजा आराधना मन्यते। नृत्य संगीत कलाभिः जीवनं सुन्दरं भवति। नृत्येन शारीरिक व्यायामः भवति। अहं बाल्यात् शास्त्रीय नृत्यं जानामि। मह्यं शास्त्रीय नृत्यस्य कथक नृत्यम् अतीव रोचते। अस्तु, धन्यवादः। जयतु भारतं, जयतु संस्कृतम्। प्रतिभा भगिनी नामानुसारं प्रतिभाशालिनी अस्ति। अन्तर्राष्ट्रीय कार्यक्रमः अपि सा कृतवती अस्ति। धन्यवादः भगिनी। भगवती लस्करी अस्ति वा? जगदीश दमेलिया, हास्य कणिका।
જગદીશભાઈ દમેલિયા. હેલો સર, મારો ટર્ન જતો રહ્યો છે. હા વદતુ આમ. શું નામ? કેના. ओके एकम श्लोकम वदतु एकम श्लोकमेव एकम श्लोकम गायतु गीतायाः एकम श्लोकम ओके सर. वदतु गायतु श्रीमद् भगवद गीता अथ चतुर्थ अध्याय ज्ञान कर्म संन्यास योग. श्री भगवानुवाच यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे. थैंक यू. धन्यवादः. जगदीशभाई दमेलिया हास्यकणिका वदतु. नास्ति. ज्योति लाकडावाला असत्य विनाशाय कथा वदतु. ज्योति लाकडावाला. आम प्रता. आम हाँ. मम नाम ज्योति लाकडावाला अस्ति. अधुना अहम् एकां वार्तां कथयामि. तस्य शीर्षकः अस्ति असत्य सर्वनाशाय. रामपुर नामस्य एकः ग्रामः अस्ति. तस्य मध्ये गोपाल नाम एकः बालः निवसति. तस्य देवदत्त नामस्य एक मित्र आसीत्. देवदत्तस्य समीपे बहवः अजाः सन्ति. गोपालः देवदत्तस्य अजाः वने अरक्षत. सः प्रतिदिनम् आक्रोशत. व्याघ्रः आगच्छत व्याघ्रः आगच्छत. यदा कृषिवलः तत्र सत्वरम् आगच्छत तदा सः अहसत अकथयत् च व्याघ्रः तु नास्ति. एवं पुनः पुनः अभवत्. तदा एकदा तु व्याघ्रः आगच्छत एव. सत्यं व्याघ्रः आगच्छत. गोपालः उच्चाक्रोशत. क्षेत्रपाल आयच्च परन्तु कोऽपि तत्र न आगच्छत. जनः अवदत् अद्य वयं न गच्छामः. सः वञ्चकः. सर्वदा असति एव वदति. यदा जनाः न आगच्छन्ति तदा सः व्याघ्रः गोपालस्य अजः अभक्षयत्. अतः उक्तम् उपहास नाशाय एव. असत्य सर्वनाशाय विनाशकाले विपरीत बुद्धिः. अतः सर्वेभ्यः निवेदनमस्ति यतः कदापि जीवने असत्यं न वदामः. कस्यापि कृते उपहास अपि न कुर्मः इति वार्तायाः सारस्ति. जयतु संस्कृतं जयतु भारत. नमो नमः. उत्तमं. शिल्पा भगिनी एक पात्र अभिनय करी सदी. शिल्पा बेन पटेल. नमो नमः सर्वेभ्यो. मम ध्वनि आयाति? आम आम आयाति. हाँ श्रूयते. वयं सर्वे महाभारतस्य नारीरत्नं द्रौपदी जानीमः. अद्य अहं द्रौपद्याः पात्रं करिष्यामि. पुरुषभायाः दृश्य अस्ति. पितामह, अहं भवतः कुलवधू द्रौपदी प्रणमामि. भवान् कः आशीर्वाद दास्यति?
भवान् पुरुषश्रेष्ठः महावीरः श्रेष्ठ विद्वान् च अस्ति। वदतु किं भवान् सिंहासनस्य एव रक्षावचनं दत्तवान्? किं सभायां कुलमर्यादा कोऽपि महत्त्वं नास्ति? किं भरतवंशस्य एषा परम्परा अस्ति? पितामह भवान् पश्यतु पश्यतु माम्, अहं कुलमर्यादाः उपरि एक प्रश्नचिह्नम् अस्ति। यदि यः स्वयं पराजितः अस्ति तर्हि कथं सः अन्यं द्रुते स्थापयितुं शक्यते? पितामह भवतः शास्त्रज्ञानं किं यः कथयति? एषः प्रश्नः न केवलं मां किन्तु सर्वनारयः च भूम्याः च मातुः च प्रश्नमस्ति। एक मनुष्यस्य प्रश्नमस्ति। यदि पत्युः सम्पत्ति अस्ति तथा सः स्वयं एव द्रुते पराजितं भवति, तस्य पत्नी अपि पराजितं भवति, तर्हि कथं सः पुनः स्वस्य पत्नी पुनः द्रुते स्थापयति? तथा यदि पत्युः सम्पत्ति नास्ति तर्हि पत्नी स्वतन्त्रम् अस्ति। भवत्याः पृष्ट्वा एव सः तां द्रुते स्थापयितुं शक्यते। वदतु काकाश्री विदुर, महात्मा विदुरस्य विदुनीति कः यः अस्ति वा? एवं अस्ति किं भर्तुः स्वपत्नीं दातुम् अधिकारः अस्ति वा? हे धनञ्जय, हे पाण्डुपुत्र, हे अर्जुन, किं पत्न्याः आत्मसम्मानं कर्तुं भर्तुः धर्म नास्ति? ओ ममः दर्पतः एव एषा परिणाम अस्ति। यदि अहम् अन्धस्य पुत्र अन्धम् इति न वदत् तर्हि एतत् मया न अभवत्। किन्तु यत्र नार्यस्तु पूज्यन्ते तत्र रमन्ते देवता। एतत् वेदवाक्यं भवन्तः सर्वे पापवृक्षस्य छायायाम् उपविशन्ति। भवन्तः मौनम् उचितं नास्ति। यः शूरवीरः, यः महापुरुषः, आर्यपुत्रः, कुरुश्रेष्ठः, तस्य एतादृशं मौनं न शोभते। हे कृष्ण, हे माधव, हे कृष्ण, हे यादव, हे सखा, रक्ष माम। नमो नमः। जयतु संस्कृतं, जयतु भारतम्। उत्तमं भगिनी, सर्वेषां कृते आनन्दस्य विषयः। अस्माकं बालकेन्द्रस्य शिक्षिकारूपेण कार्यं करिष्यति, उत्तमं कार्यं करोति, अस्माभिः सह सदैव भवति। धन्यवादः। अग्रे दीप्ति भगिनी, दीप्ति अध्वर्यु। आं महोदय। सर्वेभ्यः नमो नमः। मम नाम दीप्ति अध्वर्यु। अहं पुनानगरे निवसामि। इदानीम् अहं सूरत् नगरे अस्मि। अहम् एका गृहिणी अस्मि। मह्यं संस्कृत भाषा अतीव रोचते। अहं संस्कृत संभाषण शिबिरे बहु आनंद प्राप्तवती। अहं प्रतिदिनं कदा नववादनं भविष्यति इति प्रतीक्षां कृतवती। मम उत्साहवर्धनाय भवन्तः सर्वे प्रयत्नं कृतवन्तः, अतः अहं धन्यवादं करोमि। अहं संस्कृत भारत्याः बहु आभारी अस्मि। इतोपि प्रोफेसर भरत भाई, माला भगिनी एवं सुरेश भाई कृते मम धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। धन्यवादः भगिनी, उत्तमम्। अग्रे परेश भाई देसाई, कथा संक्षेपेण वदतु। सर, आम्। मारो टर्न जतो रह्यो छे। किम नाम, शुं नाम छे? मम नाम तुषार सोनिग्रा अस्ति। वदतु। केवलम् एकमेव, हास्यकनिका एका एव, अधिकं न। तुषार सोनिग्रा हास्यकनिका वदति, एका एव वदतु। हरि ओम वदतु तुषार। हरि ओम।
गृहस्वामी वदति अतिथिं प्रति भवान् आगच्छतु स्वान् भयं न अनुभवतु। अतिथि वदति किं सः न दंसति? गृहस्वामी वदति तस्य दंसन स्वभावः अस्ति वा न वा इति अहम् अपि न जानामि, यतः एतस्य स्वभावस्य परीक्षणम् अधुना भविष्यति। ओके, धन्यवादः। परेश भाई देसाई हाँ। कथा वदिष्यति। सर्वेभ्यो नमो नमः। मम नाम परेश देसाई अस्ति। अहं वार्ता कथयामि। केनचित् धूर्तेन पक्षिपालकेन एकः शुकः मनुष्य इव वक्तुं शिक्षितः। कस्मिंश्चित् अपि प्रश्ने कृते अत्र कः सन्देहः इत्येव सः शुकः वदति। एकदा सः पक्षिपालकः तं शुकं नरेशस्य समीपम् अनयत्। तत्र राजसभां प्रविश्य पक्षिपालकेन उक्तं, हे राजन्, अयं शुकः मनुष्य इव सर्वभाषणं वदति। पक्षिपालकस्य एतद् वचनं श्रुत्वा राज्ञा शुकं प्रति प्रश्नः कृतः, हे शुक, किं त्वं सर्वदा मनुष्यस्य वाचं वदसि? शुकेन उक्तम्, अत्र कः सन्देहः इति। तेन उत्तरेण अतीव सन्तुष्टः सः राजा तस्मै पक्षिपालकाय लक्षरूप्यकाणि ददौ। पश्चात् स्वमन्दिरो शुकं नीत्वा तत्र उत्तमे स्थाने तं स्थापित्वा यदा प्रश्नः कृतः तदा सर्वस्य अपि प्रश्नस्य अत्र कः सन्देहः इति एवं उत्तरं तेन शुकेन दत्तं। तदा कुपितेन राज्ञा पुनः शुकं प्रति प्रश्नः कृतः, रे शुक, त्वम् अत्र कः सन्देहः इति एव वक्तुं जानासि? शुकेन उक्तम्, अत्र कः सन्देहः इति। तदा सः राजा तं शुकं पुनः पृष्टवान्, रे शुक, तर्हि किम् अहं मूर्खः यत् मया बहुमूल्येन त्वं क्रीतः? शुकेन उक्तम्, अत्र कः सन्देहः इति। नमस्तु। अस्तु। हाँ, धन्यवादः। गिरीश पारेख महोदयः मम जीवनं रिक्तकर्गजं केवलं निमिषद्वयं गीतं गायतु। गिरीश पारेख महोदय। आम। धन्यवाद सर। कोरा कागज था मन मेरा अनुवादेन संस्कृतम। हे हे हा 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 रिक्तं कर्गदम् इव मनो मम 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 अलिकं नाम अस्मिन् तव तव रिक्तं कर्गदम इव मनो मम अलिकं नाम अस्मिन् तव शून्यम् अङ्गणं जीवनं मम उषितं प्रेम अस्मिन् तव भग्नो न भवेत् स्वप्नम् अहं तु बिभेमि स्वप्नेषु दिवानिशम् अहं भाव्यामि भग्नो न भवेत् स्वप्नम् अहं तु बिभेमि स्वप्नेषु दिवानिशम् अहं भाव्यामि अंजनानचित्त नेत्रे मते भंगिमास्ते रिक्त दर्पण इव मनो मम कुचित रूपम अस्मिन् रिक्तं कर्गदम इव मनो मम अलिकं नाम अस्मिन् तव सौख्यम् अतीतं मया
निद्रावियुक्ता नक्तं समस्तं वन्दे निमग्ना सौख्यमपितं मया निद्रावियुक्ता नक्तं समस्तं वन्दे निमग्ना वदेयं किमग्रे स्नेहे गुडे मनो न रमते हरिरिव मन मन इदम् अभवमिं मित्रमदं तव रिक्तं कर्गदम इव मनो मम अलिकं नाम अस्मिन् तव उपवने पुष्पाणां विकसन पूर्वम् आवयो नेत्राणां मिलनात् पूर्वम् उपवने पुष्पाणां विकसन पूर्वम् आवयो नेत्राणां मिलनात् पूर्वम् क्वयि मेलापा मेलनानि निश्चेवचम् भग्नकारकं मनो मम अभवद विदूरिदं तव रिक्तं कर्गदम इव मनो मम अलिकं नाम अस्मिन् तव। धन्यवाद। उत्तमं महोदय। सर्वेभ्यः निवेदनम् ये अवशिष्टाः सन्ति, हर्षदे पटेल महोदयस्य पुत्री अस्ति, तृषा हेतु नृत्यं करिष्यति, अभिनयनृत्यं, किन्तु तत्पूर्वं वयम् अस्माकम् अतिथयः सन्ति, तेषां वयं प्रवचनं शृण्मः, अनन्तरं वयं पूर्णं कुर्मः एव। अस्माभिः सह अम्रोली माधव विद्याभवनस्य मुख्य निर्देशकः अस्ति, आचार्यरूपेण कार्यं कृतवान् अस्ति, पूर्वं सूरत महानगरे अपि सब्जीभाई पटेल महोदय अस्माभिः सह अस्ति। वर्षेभ्यः अस्माकं कार्यक्रमाः अपि भवन्ति, तत्र वयं तेषां विद्यालये कार्यक्रमाः वयं कुर्मः। भरतनाट्यं नृत्यस्य नीता भगिन्याः अपि कार्यक्रमाः भवन्ति, संस्कृतस्य कार्यक्रमाः भवन्ति, संस्कृति बहु प्रीतिः अस्ति। तेषां महोदयस्य वयं हार्दं स्वागतं कुर्मः। अहं सब्जीभाई पटेल महोदय निवेदयामि, अस्मभ्यम् आशीर्वचनं ददातु। सब्जीभाई महोदय। हेलो हेलो हाँ, नमस्ते ભરતભાઈ, महोदय। हाँ, નમસ્કાર। नमस्कार। તમે આપણી ધરોહર તમે બધા મિત્રો જીવિત રાખો છો। નાના વિદ્યાર્થીઓથી લઈને તમે બધા મોટા વ્યક્તિઓએ ખૂબ સરસ રીતે સંસ્કૃતની અંદર રજૂઆત કરી। હું તો સાયન્સનો વિદ્યાર્થી છું, એટલે મને સંસ્કૃતની અંદર 8મા 9મા ભણ્યા હતા ત્યારે આવડતું હતું। અત્યારે તો ખાસ કંઈ ગ્રીપ નથી, પણ બધો આનંદ થયો કે સરસ રીતે તમે વિવિધતાની રજૂઆત કરી। અભિનંદન આપ સર્વે બધાને। આભાર। हाँ, हाँ, धन्यवाद महोदय। सौजीभाई नमो नमः। माला भगिनी वदतु। नमस्कार नमस्कार बेन, नमस्कार। माला भगिन्या बहु योगदानम् अस्ति अस्माकं તમે परिवारे, सौजीभाई परिवारे ખૂબ સારી મહેનત કરો છો। ભરતભાઈ છે, सौजीभाई अग्रज भ्राता अस्ति। मम अग्रज भ्राता अस्ति सौजीभाई। धन्यवाद भ्राता। भवत्याः योगदानम् अति उत्तम अस्ति, तदा अहं सम्यक् रूपेण धाराप्रवाहेण वक्तुं शक्नोमि। આપણે બધાની ફરજ છે। ના, તમે જો અમને આ નહીં આપ્યું હોત તો અમે આટલું સરસ કામ નહીં કરી શકતા। ઝૂમનો બહુ પ્રતાપ છે। મને તમે તક આપી છે સેવા કરવાની। અમે તો વારંવાર તક લઈશું સૌજીભાઈ। શ્યોર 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 100%। તમારે તમારા છોકરાઓએ ભાગ લીધો તો તમે બધી સ્પર્ધા સ્પોકન શ્લોક હરીફાઈમાં। હા, તો પ્રિન્સિપલનો ફોન આવ્યો હતો, પ્રાચાર્ય મહોદય ભાગ છે। ધન્યવાદ પ્રતાપ સર। ઓકે, થેન્ક યુ महोदय। नमस्ते, धन्यवादः। अस्माभिः सह सुरेश मास्तर महोदय अस्ति, राष्ट्रीय स्वयंसेवक संघस्य महोदय निवेदयामि, अस्मभ्यम् आशीर्वचनं ददातु। सुरेश मास्तर महोदय, हार्दं स्वागतम्। धन्यवाद। या देवी सर्वभूतेषु
सरस्वती रूपेण संस्थितां नमस्तस्यै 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 नमो नमः। मां सरस्वतीની કૃપા આપ સર્વે ઉપર સદૈવ રહે એવી અંતઃકરણથી હું પ્રાર્થના કરું છું। સર્વેભ્યો નમો નમઃ। સુરતમાં પ્રથમવાર ઓનલાઈન સંસ્કૃત સંભાષણ વર્ગમાં જેઓએ યોગદાન આપ્યું છે એવા પ્રોફેસર ભરતભાઈ વ્યાસ, માલાબેન દેસાઈ, સુનિલભાઈ અગ્રવાલ, શ્રી વિશાલભાઈ જોશી, સુરતના સંયોજક આપ સુરેશજી, ડોક્ટર સુરેશજી અવૈયાજી, સંસ્કૃત ભારતી ગુજરાત બોર્ડના અધ્યક્ષ શ્રી જયશંકરભાઈ રાવલજી। આમ તો દુનિયા જ્યારે સાંકેતિક ભાષામાં વાત કરતી હતી ત્યારે આપણા ઋષિ મુનિઓ એ વખતે સંસ્કૃત ભાષામાં જ્ઞાન પ્રાપ્ત કરતા હતા અને જ્ઞાનનું આદાન પ્રદાન કરતા હતા। એ ખૂબ ઊંચી વાત છે અને એટલે એવું કહેવાય છે કે સંસ્કૃત ભાષા એ દુનિયાની સૌથી પ્રાચીન ભાષા છે। સંસ્કૃત ભાષા એ બધી ભાષાની જનની છે। આ પ્રાચીન ભાષાને જીવંત રાખવા માટે સંસ્કૃત ભારતી દ્વારા સુરતમાં 10 દિવસ ઓનલાઈન સંભાષણ વર્ગનું આયોજન થયું છે અને જેમાં 400 થી વધુ શિક્ષાર્થીઓએ ભાગ લીધો છે। આનંદની વાત છે। વિદ્વાનો દ્વારા આ પ્રયાસ થયો છે। રાષ્ટ્રીય સ્વયંસેવક સંઘ વતી હું આપ સર્વેને અભિનંદન પાઠવું છું અને ભાવિ સફળવા માટે ખૂબ શુભેચ્છા પાઠવું છું। આશરે 2500 વર્ષ જૂની એ પણ સંસ્કૃત ભાષામાં થઈ મધુર, સરળ અને સુંદર ભાષા માં જ ખગોળ વિદ્યા, આયુર્વેદ, ચાણક્યનું અર્થશાસ્ત્ર, નક્ષત્ર વિદ્યા, સંસ્કૃત ભાષા આ બધું સંસ્કૃત ભાષામાં જ હતી। આ સરળ ભાષા આપણા વ્યવહારમાં પણ જાણતા અજાણતા આપણે રોજ કરીએ છીએ। જેમ કે અત્યારે ગીતાના શ્લોકો બેને ઉચ્ચારણ કર્યું। સ્વાભાવિક રીતે ગુરુ બ્રહ્મા, ગુરુ વિષ્ણુ, ગુરુ દેવો મહેશ્વરા, ગુરુ સાક્ષાત પરબ્રહ્મ તસ્મૈ શ્રી ગુરુવે નમઃ। સર્વે ભવંતુ સુખિનઃ, સર્વે સંતુ નિરામયાઃ, સર્વે ભદ્રાણિ પશ્યન્તુ મા કશ્ચિદ દુર્ભાગ ભવેત। આમ સંસ્કૃત ભાષા તો આપણા વ્યવહારમાં છે જ, પણ આ બધાએ જે કૃતિ રજૂ કરી, દ્રૌપદી પાત્ર જે ગીત ગાયું પૂરા કાગળ સંસ્કૃતમાં ટ્રાન્સલેટ કરીને, વાર્તાઓ કેટલીક આપણે રજૂઆત કરી, અભિનય નૃત્ય થવાનું છે એ પણ આપણે જોવાનો એક લાભ મળશે। આ બધા જ કાર્યક્રમો જે સંસ્કૃત ભાષામાં થયા એનાથી મન પ્રફુલ્લિત થયું છે। નાનાથી યુવાનોથી માંડીને મારા જેવા મોટી ઉંમરના, મારી 73 વર્ષની ઉંમર છે ને આ સાંભળીને, આ વાંચીને, આ સાંભળીને મને પણ એવું લાગે છે કે મારે સંસ્કૃત ભાષા, આમ તો સંસ્કૃત થોડું જાણું છું પણ સંભાષણ કરવામાં થોડી તકલીફ થાય છે। આપણા પ્રયાસથી મારા જેવાને પણ એક આનંદની અનુભૂતિ થાય છે અને હૃદયમાં લાગણી પણ છે કે ફરીથી આપણે સંસ્કૃત ભાષા બોલતા ચાલતા શીખવું જોઈએ અને બીજાને શીખવાડવું જોઈએ। અત્યારે જેઓએ ભાગ લીધો છે, જેઓ સંસ્કૃત ભાષા શીખ્યા છે, ખૂબ સુંદર સંવાદ કર્યો। ઈશ્વરને પ્રાર્થના કરીએ કે આ જે ભાષા આપણે શીખી છે, જાણી છે, બોલીએ છે એ બીજાને પણ આપણે આપીએ। આમ તો શ્રાવણની પૂર્ણિમા એ સંસ્કૃત ભાષાના દિવસ તરીકે આપણે જાણીએ છીએ અને યોગાનુયોગ ભાઈ બહેનને રક્ષાબંધન પણ કરે છે। મને એવું લાગે છે કે સંસ્કૃત ભાષાના સૂત્રથી આપણે બીજા ભાઈઓને બાંધીએ, અર્થાત એ લોકોને પણ ભાષા શીખવીએ। આજ આપણી પાસેથી અપેક્ષા છે। ખૂબ સમય થઈ ગયો છે, વાત તો ઘણી બધી કહેવાની છે, પણ સંસ્કૃત ભારતી દ્વારા ભવિષ્યમાં સંસ્કૃત ભાષાના પ્રસારમાં ઉચ્ચ શિખરો ઉપર પહોંચે એવી શુભેચ્છા આપું છું। અસ્તુ જયતુ સંસ્કૃતમ। જય ભારત। धन्यवाद महोदय। अस्माभिः सह गुजरात संस्कृत बोर्ड तस्य अध्यक्ष महोदयाः जयशंकर रावल महोदयाः उपस्थिताः सन्ति।
अस्माकम् आमन्त्रणं स्वीकृत्य प्रारभ्य इदानीम् अस्माभिः सह अस्ति महोदयस्य हार्दं स्वागतं करोमि। महोदयस्य अध्यक्षीय प्रवचनं वयं शृण्मः। महोदय हार्दं स्वागतं। जयशङ्कर रावल महोदयः। धन्यवादः। दृश्यते श्रूयते? आम् आम्। अस्तु महोदय। इदानीम् आन्तर्जालमाध्यमेन संस्कृत सम्भाषण वर्गस्य समापन कार्यक्रमे आगताः मान्यवराः अतिथिविशेषाः सुरेश भाई मास्तर महोदयाः तथैव अत्र केचन ज्येष्ठाः वरिष्ठाः वर्गे एव भागं स्वीकृतवन्तः। तादृशाः अपि बहवः सन्ति, तदपि अत्र अहं पश्यामि। यथा किशोर भाई पटेल महोदय अस्ति, शिल्पाबेन अस्ति, सौजी भाई स्वयमपि कार्यक्रमे अस्ति, तथैव धनंजय महोदय अपि। महोदयस्य तु आशीर्वादः अपि अस्माभिः प्राप्तः। USA तः मुकुंद भाई सदृशाः अपि सन्ति। पुनश्च संस्कृतम् अर्थात् ब्राह्मणानां भाषा, पंडितानां भाषा अत्र कुत्र दृश्यते? संस्कृतं सर्वेषाम् अस्ति। संस्कृतं सर्वत्र अपि अस्ति। सिंगापुरे अपि संस्कृतम् अस्ति, USA मध्ये अपि संस्कृतम् अस्ति, पूना मध्ये अपि संस्कृतम् अस्ति, अरे बंगाले अपि संस्कृतम्। अत्रैव वयं सर्वे दृष्टवन्तः खलु। अतः संस्कृतं सर्वेषाम् अस्ति। संस्कृतं ब्राह्मणानां भाषा, पंडितानां भाषा केवलं न, सर्वेषाम् अस्ति। अतः अत्र अस्माभिः तत् सर्वमपि द्रष्टुं विविधः वृत्तयः ये कुर्वन्ति, यथा तादृशाः अपि तत्र बहवः सन्ति। तेषु आरक्षकः अपि अस्ति। अतः आरक्षकाणामपि भाषा संस्कृतं किमर्थं न भवेत्? भवितुमर्हति। महोदयेन चिन्तन महोदयेन प्रतिपादितम् अस्ति अद्य। सः आनन्दस्य विषयः अस्ति। तथैव अस्माभिः संस्कृतं समाजं नेतव्यमस्ति। वयं जानीमः इदानीं नेशनल एजुकेशन पॉलिसी नूतना घोषिता अस्ति। इदानीं प्रति राज्यं तस्य विषये चर्चा चिन्तनं चलति। गुजरात राज्ये अपि उच्च शिक्षणे पुनः स्कूल शिक्षण मध्ये अपि शालाकीय शिक्षणे अपि टास्क फोर्स रचिता अस्ति। अर्थात् तादृशी एका समिति स्कूल शिक्षण विषये अस्माभिः चिन्तितमस्ति किञ्चित्। अतः संस्कृत भारती अपि प्रयत्नशीलः तु अस्ति एव, परन्तु संस्कृत बोर्ड अपि अत्र प्रयत्नशीलः अस्ति। अतः वयं ये टास्क फोर्स मध्ये ये जनाः सन्ति, सभ्याः सन्ति, सर्वान् सामान्यतः मेलितुम् अस्माभिः प्रयत्नः कृतः। किमर्थं प्रयत्नः? प्रथमकक्षातः गुजरात राज्ये संस्कृतं भवेत्। इदानीं षष्ठमी कक्षातः आरम्भः अस्ति, परन्तु प्रथमकक्षातः द्वादशपर्यन्तं तु शालाकीय शिक्षणमस्ति। तर्हि तत्र संस्कृतम् अनिवार्यरूपेण भवेत्। तदर्थं प्रयत्नः प्रचलति, परन्तु केचन प्रयत्नं कुर्वन्ति, तेन न चलति। ये प्रयत्नं कुर्वन्ति, यथा संस्कृत बोर्ड अस्ति, संस्कृत भारती अस्ति, अन्येपि
कांश्चन संस्था तादृशी अस्ति, ताः सर्वा समाजतः अत्र आगताः सन्ति। अतः समाजम् अपि संस्कृतं गच्छेत्। अस्माकं बालकाः, अस्माकं पौत्राः पौत्र्यः एते सर्वे अपि प्रथमकक्षातः संस्कृतं पठेयुः। तदर्थं सर्वकारस्य अपि निर्णयः भवेत्। तदर्थं यदा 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 आवश्यकता भवति तथा तथा वयं सर्वे मिलित्वा प्रयत्नं कुर्मः। एकम्। द्वितीयम्, अस्माकं ये घोषणा जाता अस्ति राष्ट्रीय शिक्षा नीति, तर्हि नीतौ तत्र स्पष्टतया लिखितम् अस्ति अस्माकं संस्कृतिः अस्ति। तर्हि संस्कृति कुतः अस्ति? संस्कृततः। अतः संस्कृतस्य संरक्षणं भवति चेत् संस्कृत्याः संरक्षणं भविष्यति। अस्माकं सर्वे ग्रन्थाः, सर्वाणि शास्त्राणि संस्कृतेन एव लिखितानि सन्ति। अतः संस्कृति शास्त्रतः संस्कृति निष्पन्ना, परन्तु शास्त्रस्य भाषा का अस्ति? संस्कृतम्। अतः संस्कृतस्य संरक्षणम् आवश्यकम् अस्ति। अतः प्रथमकक्षातः संस्कृतम् अनिवार्यं भवेत्। पुनः इदानीमेव एषा नूतना शिक्षानीतौ तत्रैव स्पष्टतया लिखितम् अस्ति यथा आङ्ग्लभाषायाः पाठनम् आङ्ग्लमाध्यमेन भवति, हिंदी माध्यमेन भवति, अस्माकं प्रादेशिकभाषा गुजराती तु गुजराती माध्यमेन एव भवति। परन्तु संस्कृतम् अपि संस्कृतमाध्यमेन एव पाठनीयम्। तदा इदानीं नूतना शिक्षानीतौ तत्र स्पष्टतया लिखितमस्ति। अतः आगामी काले प्रथमतः संस्कृतस्य आरम्भः भवति, तर्हि तादृशानां पुस्तकानां रचना अपि करणीया भविष्यति। संस्कृतमाध्यमेन पाठयितुं शिक्षकाः अपि आवश्यकाः भवति। पुनः समाजे अपि सर्वत्र संस्कृतम् अस्माभिः नेतव्यम् अस्ति चेत् तादृशाः संस्कृतसम्भाषणशीलाः सम्भाषण पाठयितुं शक्ताः शिक्षकाः सामाजिकजनाः अपि आवश्यकाः भविष्यन्ति। तदर्थम् एषः अस्माकं प्रयत्नः अस्ति ऑनलाइन माध्यमेन संस्कृतपाठनं। पुनः ऑफलाइन अर्थात् इदानीं परोक्षरूपेण वयं पाठयामः, परन्तु इतः परं कोरोना काल सामान्यतया गतः अस्ति, पूर्णतया न गतः। परन्तु इदानीं यथा पूर्वं कालः आसीत्, या स्थितिः आसीत्, इदानीं सा स्थितिः किञ्चित् न्यूना जाता अस्ति। इतः परं शनैः शनैः न्यूनं सर्वं भविष्यति। अतः पुनः वयं परोक्षतः प्रत्यक्षं प्रति गच्छामः, तदा प्रत्यक्षं सम्भाषणशिबिरमपि वयं पाठयामः। अतः सरलमानकेन संस्कृतम् अपि अस्माभिः पाठनीयं। वयं जानीमः सर्वकारद्वारा अपि संस्कृतं स्वीकृतमस्ति। अस्माकं बहूनि ध्येयवाक्यानि संस्कृतेनैव सन्ति। यथा भारत सर्वकारस्य अपि वयं जानीमः सत्यमेव जयते, यतो धर्मस्ततो जयः। अनन्तरं टेलिफोन विभाग अस्ति, तार टपाल वयं वदामः, तर्हि तेषामपि किमस्ति? अहर्निशं सेवामहे। LIC मध्ये तु वयं जानीमः योगक्षेमं वहाम्यहम्, एतत् सर्वं तु अस्ति एव। अतः इदानीमपि सर्वकारद्वारा नूतनशिक्षानीतौ संस्कृतस्य प्रति बहु आदरः अस्ति। संस्कृतम् आगच्छेत्, तदर्थं तेषामपि प्रयत्नः अस्ति, परन्तु समाजबलम् अपि तत्र आवश्यकम् अस्ति। तद् अस्माभिः चिन्तनीयम्। पुनः एकं निवेदनं कृत्वा अहं विरमामि। इदानीं नूतना जनगणना आगमिष्यति। जनगणना समये ये आगच्छति, सामान्यतः कोऽपि शिक्षकः भवति, सर्वकारी कर्मचारी भवति, अन्य कोऽपि भवितुमर्हति। परन्तु ते सर्वे किं कुर्वन्ति? तत्र भाषा सम्बन्धी उल्लेखः करणे भवति, ते स्वयमेव लिखति गुजराती, अन्यथा हिंदी। तत्र अस्माकम् अवधानं भवेत्
वयं लेखयामः तत्र मम भाषा संस्कृतम् अस्ति, मम परिवार जनाः ये सन्ति सर्वेषां भाषा संस्कृतम् अस्ति, तत्र लिखितं भविष्यति। अहं लेखयामि, भरत भाई लेखयति, किशोर भाई लेखयति, अन्ये अन्ये यत्र ये आगताः सन्ति सर्वे लेखयन्ति। अनन्तरं वयं प्रेरणां दद्मः। भवतु जानाति न जानाति किमपि, परन्तु संस्कृतभाषा मम भाषा मम मातृभाषा संस्कृतम् अस्ति। एवं वयं लेखयामः चेत् तत्र गणनायां संस्कृतभाषिणः कति सन्ति तदाधारेण सर्वकार्यस्यापि निर्णयाः भवन्ति। अतः तत्र अस्माकम् अवधानं भवेत्। वयं निश्चयेन संस्कृतं लेखयामः, अनन्तरम् अन्येभ्यः प्रेरणाम् अपि दद्मः। तर्हि अत्र किशोर भाई पटेल महोदयस्य अपि धन्यवादं करोमि, शिल्पा भगिनी, अनन्तरं सजीव भाई पटेल महोदय, धनंजय भाई, एतेभ्यः सर्वेभ्यः अहं धन्यवादं ददामि। तर्हि एकं पुनः मम अन्तिमं निवेदनमस्ति। भरत भाई जानाति, मम विस्मरणमस्ति, नाम न जानामि, परन्तु धनंजय भाई अस्ति चेत् सः अपि शृणोति एव। हा, अस्तु। अत्र अस्माकं सूरत महानगरे एकः जनः अस्ति, तेन स्वगृह पञ्जीकरणं संस्कृतेन कारितमस्ति। आम्। हा, सः कः? तस्य अन्वेषणम् अस्माभिः करणीयमस्ति, तस्य परिचयः अस्माभिः प्राप्तव्यः, सम्पर्कः करणीयः, परिचयः प्राप्तव्यः। सः अस्माकं कार्यकर्ता कथं भवेत्, सः संस्कृतसम्भाषणशील कथं भवेत्, तेन किमर्थं संस्कृतेन पञ्जीकरणं कारितमस्ति तदपि अस्माभिः ज्ञातव्यमस्ति। सः संस्कृत अनुरागी अस्ति, अतः अस्माभिः तस्य पुरतः गत्वा सम्पर्कम् आनीत्वा सः अपि अस्माकं कार्यकर्ता भवेत्, तत्र अवधानम् अस्माकं भवेत्। मुकुंद भाई महोदयस्य, चिंतन भाई महोदयस्य, अन्ये ये सन्ति सर्वेषाम् अहम् अभिनन्दनं करोमि, धन्यवादं करोमि। जयतु संस्कृतं, जयतु भारतम्। उत्तमं महोदय। अस्माभिः सह जनाः सन्ति, ते सर्वे उत्तमाः सन्ति, कार्यकर्तारः अपि भविष्यन्ति, तेषां संस्कृते बहु प्रीतिः अस्ति, बहु उत्तमरीत्या ते पठितवन्तः सन्ति। प्रति शनिवासरे अस्माकं रात्रौ 9 वादने साप्ताहिकमेलनं भवति, तत्र एते सर्वे आगमिष्यन्ति एव, तत्र न शङ्का। आगामी सप्ताहे अस्माकं सूरत महानगरे बालकेन्द्रस्य प्रारम्भः अपि भविष्यति, तत्र शिक्षिकारूपेण शिल्पा भगिनी अपि पाठनं करिष्यति इति निश्चितम् अस्ति। धन्यवादः, बहु उत्तमं, बहु उत्तमं। एकः श्लोकः अस्ति, भवान् जानाति एव, सन्तोषः त्रिषु कर्तव्यः। स्वदारे भोजने धने। सन्तोषः कुत्र कुत्र करणीयः? तर्हि स्वदारे, स्वपत्नी, तत्र सन्तोषः करणीयः, भोजने सन्तोषः करणीयः, धनसम्पादने सन्तोषः करणीयः। त्रिषु, परन्तु त्रिषु चैव न कर्तव्यः। कुत्र न कर्तव्यः? स्वाध्याये, स्वाध्याये न कर्तव्यः, पुनः जप करणे न कर्तव्यः, दान कर्तुं न कर्तव्यः। अतः तद् अवधाने भवतु। अस्तु। हा, धन्यवादः। शान्ति शान्ति शान्ति। अग्रे अस्माभिः सह अस्ति हर्षदेव पटेल महोदयः, महोदयस्य पुत्री तृषा हेतु अभिनयगीतं करिष्यति। हरि ओम्। तृषा तथा हेतु। हाँ जी साहब। हाँ साहब। आम हाँ। ऑडियो न चलति महोदय, ऑडियो म्यूट अस्ति। हर्षद भाई ऑडियो म्यूट अस्ति। हरि ओम हर्षद भाई। ऑडियो म्यूट अस्ति। हाँ ओके ओके। हाँ सरस सरल मनोज्ञ मंगल देव भाषा संस्कृतम मधुर भाषा संस्कृतम मृदुल भाषा संस्कृतम मृदुल मधुर मनोहर अमृत तुल्य भाषा संस्कृतम देव
संस्कृतम् वेदभाषा संस्कृतम् भेदभावविनाशकं खलु दिव्यभाषा संस्कृतम् भाषा संस्कृतम् अमूलभाषा संस्कृतम् सुकृति जनकृति परिलसित शुभवरद भाषा भुवन भाषा संस्कृतम् भुवन भाषा संस्कृतम् भरत भुवि परिलसित काव्य मनोज्ञ भाषा संस्कृतम् शास्त्रभाषा संस्कृतम् शास्त्रभाषा संस्कृतम् शास्त्र मृगाश भारत राष्ट्र भाषा खूप सरस. जयतु जयतु संस्कृत भाषा जयतु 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 संस्कृत भाषा अस्माकं भाषा संस्कृतं बहु समीचीनम् उत्तमम् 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 सुन्दरम् उत्तमम् बालविहार शिबिरे आगच्छन्तु. प्रवेशः प्रारम्भः. अरविन्दः अस्ति. अवैयाजी खूब खूब अभिनंदन. हरि ओम्. धन्यवाद महोदय. अन्यः कोऽपि अवशिष्टः अस्ति वा? अहं विस्मृतवान् वा नाम? अस्तु, अन्ते देमन्त्रस्य वयम् अस्माभिः सह अशोक भाई अपि अस्ति. अशोक भाई जोशी महोदयः बद्रीनाथ मन्दिरे तत्र साण्डिल्य ऋषि पाठशाला अस्ति. महोदयः प्रधानाचार्यः अस्ति. अस्मभ्यं निमेषद्वयं शुभाशीर्वादं ददाति. अशोक भाई. नमो नमः. नमो नमः. कार्यक्रम अतीव सुंदरः, लाभकरं सुखकरं हितकरं च. अतः सर्वेभ्यो अभिनन्दनानि. सुचारुतया संस्कृतस्य संरक्षणं भवेत् भवति एव. अतः सर्वेभ्यो धन्यवादाः. नमो नमः. नमो नमः. धन्यवाद महोदय. अन्ते कोऽपि अवशिष्टः अस्ति वा? अस्माभिः सह शान्तिभाई पटेल महोदय अपि संस्कृत भारत्याः गुजरात प्रान्तस्य न्यासी महोदय अस्ति. सः अपि पूर्वम् आसीत्, इदानीम् अस्ति. यदि तर्हि आशीर्वादं ददातु शान्तिभाई पटेल महोदय. अस्तु, अन्ते देवमन्त्रेण वयं शान्तिमन्त्रेण समापनं कुर्मः. भरत महोदय, शान्तिभाई महोदय अस्ति. आम् अस्ति महोदय. આમ ખૂબ સરસ કાર્યક્રમ થયો મહોદય. બધાને ખૂબ ખૂબ અભિનંદન. અને બાલ કેન્દ્રો આપણે દરેક જગ્યાએ શરૂ થાય એના માટે આપણે ઘનિષ્ઠ પ્રયત્ન કરીએ અને તમે એની શરૂઆત 1 ફેબ્રુઆરીથી કરવાનો છે જાણીને ખૂબ આનંદ થયો. બધાને ખૂબ ખૂબ શુભેચ્છાઓ. વદતુ સંસ્કૃતમ જયતુ ભારતમ. धन्यवाद महोदय. महोदय से भी संस्कृति बहु वर्षेभ्यः प्रीति अस्ति. कार्यं कुर्वन् भवति. बहुत निवृत्तः किन्तु अधिक प्रवृत्तिशीलः अस्ति. धन्यवादः. अन्ते शान्तिमन्त्रं वयं तत्पूर्वं ये सर्वे अस्माकं कार्यक्रमे आगतवन्तः 10 दिनपर्यन्तं पठितवन्तः तेभ्यः सर्वेभ्यः अद्य कार्यक्रमे अध्यक्षरूपेण गुजरात संस्कृत बोर्ड तस्य अध्यक्ष महोदयः जयशंकर भाई रावल महोदयः, अस्माभिः सह सूरत महानगरस्य राष्ट्रीय स्वयंसेवक संघस्य महोदयः सुरेश मास्तर महोदयः, सवजी भाई पटेल महोदयः,
शान्तिभाई पटेल महोदयः, ये सर्वे आगतवन्तः, अस्माकं संस्कृतभारती अध्यक्ष महोदय गुजरातस्य श्री कृष्णप्रसाद जिल्ला महोदयः, धनंजय भंज महोदयः, अशोक भाई जोशी महोदयः, तेषां सर्वेषां कृते अहं संस्कृत भारती सूरत पक्षतः अहं धन्यवादं समर्पयामि। जयतु संस्कृतं, जयतु भारतम्। शांति मंत्रः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शान्तिः। शुभरात्रिः। प्रारम्भः शुभरात्रिः। शनिवासरे साप्ताहिकेन्द्रे भविष्यति। पुनः मिलामः शनिवासरे। सर्वेभ्यो नमस्कारः। नमस्कार। नमो नमः। शुभरात्रि। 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 त्रिदेव गुरुवे नमो नमः। 10 दिनानि माला भरतमहोदय पाठनं कार्यकरोति, तेषां कृते अपि भूरि भूरि धन्यवादः, अभिनन्दनानि। सुरेश भाई खूप सरस आयोजन, भरत भाई खूप भाई, सरस, माला भगिनी, खूप माला सरस सुरेश शिल्पा भ्राता, भगिनी, हाँ, किशोर भाई, शनिवासरे मोहन पुनः भाई, वार्तालापे मिलिष्यामः। अति सुंदर कार्यक्रम। इतच सुरू સુરેશ ભાઈ જીપીએસસી માં પાસ થઈ જાઓ તો પછી આજ કલેક્ટર થાઓ તો પછી આજ કરજો। બરાબર, સુંદર કાર્યક્રમો બહુ જોઈએ એમ કે બરાબર। अस्माकं सौभाग्यं। धन्यवादः। नमो नमः। सर्वेषां नमः। सुरेशभाई सर्वेभ्यः बनाई लीजिए सुरेशभाई। शयन करोतु, शयने संस्कृते स्वप्न पृच्छतु, चेत् संस्कृत उद्धार भविष्यति। सर्वेभ्यः सूचना बालकेन्द्रस्य कृते आवेदनमपि कुर्वन्तु। वयं लिङ्क् प्रेषयामः, तत्र पूरयन्तु। अवश्यम्। 15-16 वर्षपर्यन्तं चलति बालकाः, 10वीकक्षापर्यन्तं पठति तादृशाः बालकाः बालिकाः। अस्तु, शुभरात्रि सर्वेषां कृते। पुनः मिलामः। ગ્રુપમાં રેકોર્ડિંગ મૂકજો। आम्, अवश्यम्। गणतन्त्र दिवसની हार्दिक शुभकामनाओ। उत्तमं, सर्वेभ्यः शुभकामना गणतन्त्रदिनस्य। अस्तु तर्हि मिलामः। जयतु।